परिभाव्यज व्याकरण सिद्धांत कौमुदीयम् विरच्यते। गतपाठे पररूपस्य पररूपसंधेः कानिचन सूत्राणि दृष्टानि, ततः सवर्णदीर्घसंधेः सूत्रं दृष्टम्। तत्र अनुकरणस्य ध्वनेः अनुकरणस्य विषये सूत्रम् आसीत्, अव्यक्तानुकरणस्य अतैतौ इति। ध्वनेः अनुकरणस्य कानिचन उदाहरणानि दर्शयामि, किन्तु सर्वत्र सामान्यतः अन्ते अतु इति योज्यते, सर्वत्र भवेदेव इति नास्ति। पञ्चदशी इति वेदान्तस्य कश्चन ग्रन्थः, तत्र केचन प्रयोगाः कृताः। उदाहरणार्थं तत्र पञ्चभूतेषु पृथिवी आपः इत्यादिषु के शब्दाः निष्पद्यन्ते इति विवरणं दत्तं। तत्र वायौ बीसीति शब्दनम्, बीसीति शब्दनम् इति किञ्चित् वाक्यमस्ति। अत्र बीसि इति अनुकरणम्, वायोः गमनकाले ध्वनिः निष्पद्यते, तस्य अनुकरणं बीसि इति, बीसि इति बीसि इति सवर्णदीर्घसन्धिः वर्तते। बीसि इति अनुकरणं, बीसि इति बीसि इति। अत्र पररूपस्य अवकाशः कोऽपि नास्ति, यतः अच्छब्दः नास्ति अन्ते, अतः पररूपं न भवति, साक्षात् बीसि इति बीसि इति। एवं वायु बीसि इति शब्दनम् इति वाक्यमस्ति। तथा वह्नौ भुगु भुगु ध्वनिः, वह्नौ अग्निः, वह्नौ भुगु भुगु ध्वनिः इति पदं प्रयुक्तम्। भुगु भुगु अत्रापि भुगु भुगु इति अनुकरणम्। अत्रापि पररूपं किमपि न भवति, किमर्थम्? अच्छब्दः अन्ते नास्ति, भुगु भुगु इति ध्वनिः, भुगु भुगु ध्वनिः, केवलं समासः वर्तते। एवं जले गुलु गुलु ध्वनिः इति वाक्यं प्रयुक्तं, तत्रापि गुलु गुलु इति अनुकरणं, जले उत्पद्यमानस्य ध्वनेः अनुकरणं, गुलु गुलु। जले गुलु गुलु ध्वनिः। एवं भूमौ कडकडा शब्दः इति वर्तते, कडकडा। कडकडा इत्यत्र कडत् इत्येव अनुकरणं, किन्तु तत्र अन्यः प्रत्ययः कृतः अस्ति, अतः कडकडा इति रूपं सिद्धं, कडकडा शब्दः इति। अत्र इति शब्दः कुत्रापि नास्ति, अतः पररूपसन्धिः न भवति कुत्रापि। एकत्र आसीत्, तत्र तु अर्थशब्दः एव नास्ति, अतः बीसि इति शब्दनम्, इति शब्दः अस्ति किन्तु अच्छब्दः नास्ति इति कारणात् तत्र पररूपं न भवति, सवर्णदीर्घसन्धिः भवति। एवम् अनुकरणशब्दानां
प्रयोगः ग्रन्थेषु दृश्यते वायौ बीसी इति शब्दनं वह्नौ भुगुभुगुध्वनिः जले गुलुगुलुध्वनिः भूमौ कडकडाशब्दः एवं प्रयोगः वर्तन्ते अस्तु इदं केवलम् उदाहरणत्वेन दर्शितम् अव्यक्तानुकरणस्य उदाहरणं कथं भवति इति अस्तु इतः परं तत्र सवर्णदीर्घसन्धिः तत्र वार्तिकानि आसन् तत् न दृष्टं गतपाठे ततः अनुवर्तयामः अकोकि दीर्घः इत्येव सुवचम् इत्युक्तम् अतः सवर्णे दीर्घः इति सूत्रापेक्षया अकोकि दीर्घः इत्युक्ते स्पष्टतया अवगम्यते अर्थावगमः भवति इत्युक्तं ततः वार्तिकद्वयम् अस्ति ऋतिसवर्णेर्वा इत्येकं वार्तिकं पुनः लतिसवर्णे लुवा इति द्वितीयं वार्तिकम् किमुच्यते अनेन वार्तिकेन ऋति इत्यस्ति सप्तमी विभक्तिः अतः ऋतिपरे ऋत् ह्रस्वः ऋकारः एवञ्च ह्रस्व ह्रस्वे ऋकारे परे सवर्णे सवर्णे ह्रस्वे ऋकारे परे सवर्णे इति उक्तत्वात् पूर्वमपि ऋकारः एव भवेत् ऋकारात् ह्रस्वे ऋकारे परे विकल्पेन ऋ इति आदेशः भवति उदाहरणार्थं होतृकारः ऋकारः इति वर्तते अत्र किं भवेत् अकस्सवर्णीदीर्घः इत्यनेन सवर्णदीर्घः भवेत् होतृकारः इति रूपं तु सिद्ध्यत्येव किन्तु अनेन वार्तिकेन अन्यदपि रूपं सिद्ध्यति ऋति अत्र ऋकारः इत्यत्र ह्रस्वः ऋकारः वर्तते एवञ्च ऋति परे सवर्णे ऋतिपरे ऋ इति कश्चन आदेशः विधीयते अतः द्वयोः ऋकारयोः स्थाने ऋ इति आदेशः एवञ्च होतृकारः इति रूपम् होतृकारः पक्षे होतृकारः इति रूपम् अस्त्येव सवर्णदीर्घसन्धिः अतः रूपद्वयं दत्तम् अत्र होतृकारः द्वितीयं होतृकारः इति सवर्णदीर्घः एवं ऋकारस्य विषये उक्तं तथा लकारस्य विषये अपि भवति लतिसवर्णे लुव लतिपरे लु इति कश्चन आदेशः उदाहरणार्थम् अत्रैव होतृ लुकारः इति अस्ति ऋकारस्य लुकारः सवर्णः एवञ्च सवर्णे लुकारे परे अकः सवर्णे लतिपरे लुव लु इति कश्चन आदेशः होतृकारः पक्षे सवर्णदीर्घसन्धिः भवति सवर्णदीर्घः चेत् ऋकारः लुकारः अनयोः स्थाने दीर्घः ऋकारः एव आदिश्येत अतः पुनः होतृकारः इत्येव रूपं सिद्ध्यति एवञ्च अकः सवर्णे ऋतिपरे ऋ इति कश्चन आदेशः एवम् अकः सवर्णे लतिपरे लु इति कश्चन आदेशः भवति इति आभ्यां वार्तिकाभ्याम् उच्यते अस्तु तदेव अत्र उक्तं ऋतिसवर्णे ऋ वा होत्
तृकारः होतृकारः लति सवर्णे लु वा होतृकारः पक्षे ऋकारः सावर्ण्यात् होतृकारः इति पुनः तदेव रूपम्। अत्र कश्चन विशेषः अस्ति, अयं यः आदेशः विधीयते ऋ इत्येकः पुनः लु इति अत्परः, अयं कश्चन अन्यः वर्णः इति स्वीक्रियते। किमर्थम् अत्र निरूपयन्ति, ऋतिर्वा लतिर्वा उभयत्रापि विधेयं वर्णद्वयं द्विमात्रम्। तत्र द्विमात्रम् एवञ्च अयं वर्णः ऋ इति यः वर्णः आदिश्यते तस्य मात्राद्वयं कालः। सामान्यतः ऋकारस्य एका मात्रा इत्युच्यते, दीर्घः चेत् मात्राद्वयम् इत्युच्यते, किन्तु अत्र अयम् आदेशः ह्रस्वः इव भाति, किन्तु वस्तुतः अयं ह्रस्वः ऋकारः न, किन्तु अन्यः कश्चन वर्णः मात्राद्वयं, मात्राद्वयात्मकः अयम् अन्यः कश्चन वर्णः। कथं मात्राद्वयम् अस्य आदेशस्य इति चेत्, सामान्यतः यः ह्रस्वः ऋकारः इति उच्यते तत्र रेफांशः भवति ऋकारे, अयं ह्रस्वः ऋकारः चेत् ह्रस्वः ऋकारः, ह्रस्वऋकारे रेफस्य अंशः अस्ति, केवलं स्वरांशः नास्ति, अतः ऋ परितः अच् भवति इति वदन्ति, अज् भक्तिः इति व्यवहारः क्रियते। रेफांशः वर्तते, परितः अजंशः वर्तते, रेफस्य अर्थमात्रम्, अजंशस्यापि अर्थमात्रम्, एवञ्च ह्रस्वः ऋकारः एकमात्रा, एकमात्रात्मकः इति व्यवहारः क्रियते ह्रस्वऋकारस्य विषये। किन्तु अयं यः ऋकारः इदानीम् आदिश्यमानः सः कीदृशः इति चेत्, तत्र रेफद्वयमस्ति, अत्र एकः रेफः न, रेफद्वयमस्ति मध्ये, परितः अजंशः वर्तते, एव अज्भक्तिः इति व्यवह्रियते। किञ्च रेफद्वयस्य एका मात्रा, अजंशस्य अपि एका मात्रा, अतः अस्य ऋ इत्यस्य मात्राद्वयम्। तदेव अत्र उक्तं ऋति ऋ वा लति लु वा इत्युभयत्रापि, आदेशद्वयमस्ति, ऋ इति एकः आदेशः, लु इति अपरः आदेशः, उभयत्रापि विधेयं वर्णद्वयं, वर्णद्वयं विधीयते, इदं वर्णद्वयमपि द्विमात्रम्। कथं द्विमात्रम् इति चेत्, आद्यस्य, आद्यः ऋ, आद्यस्य मध्ये द्वौ रेफौ, अत्र लिखितं रेफद्वयं मध्ये, आद्यस्य मध्ये द्वौ रेफौ, तयोः एका मात्रा, रेफयोः एका मात्रा, अभितः अज्भक्तेः अपरा, अभितः परितः इत्यर्थः, एवञ्च रेफयोः परितः अजंशः अस्ति, सेव अज्भक्तिः इति व्यवहारः, अज्भक्तेः पुनः एका मात्रा, संहत्य मात्राद्वयम्। एवं लु इति यः आदेशः अस्ति तत्रापि एवमेव वक्तव्यम्, अर्थात् तत्र मध्ये द्वौ लकारौ, लु लु मध्ये द्वौ लकारौ, परितः अज्भक्तिः, एवञ्च लकारयोः एका मात्रा, अजंशस्य एका मात्रा, संहत्य मात्राद्वयम् अत्रापि। एवञ्च
ऋति ऋवा लति लवा उभयत्रापि विधेयं वर्णद्वयं द्विमात्रम् आद्यस्य मध्ये द्वौ रेफौ आद्यः ऋ इति आदेशः मध्ये द्वौ रेफौ तयोः एका मात्रा अजभक्तेः एका मात्रा संहत्य मात्राद्वयम् एवं ल इति अपरः आदेशः तत्रापि लकारद्वयं वर्तते तयोः एका मात्रा अजभक्तेः एका मात्रा अतः मात्राद्वयम् एवञ्च अयं कश्चन अन्यः एव आदेशः ह्रस्वः ऋकारः आदिश्यते इति न ह्रस्वः चेत् एका एव मात्रा भवति किन्तु अनयोः आदेशयोः मात्राद्वयम् अतः अन्यः कश्चन वर्णः इति स्वीक्रियते लकारस्य दीर्घः नास्ति किन्तु अयं दीर्घः ऋकारः न दीर्घस्य आदेशः न कृतः अत्र उभयत्रापि ऋ इति कश्चन आदेशः ल इति कश्चन आदेशः अयं दीर्घः इत्यपि न उच्यते ह्रस्वः इत्यपि न मात्राद्वयात्मकः कश्चन वर्णः आदिश्यते उभयत्रापि तद्वदेव अस्तु इह उभयत्रापि इह उभयत्रापि नाम तत्र वार्तिकद्वयम् आसीत् तत्र ऋक ऋ इति कश्चन आदेशः कृतः पक्षे सवर्णदीर्घसन्धिः आसीत् उभयत्रापि वार्तिकद्वयेन यत्र आदेशः उक्तः इह उभयत्रापि ऋत्यकः इति पाक्षिकः प्रकृतिभावः वक्ष्यते प्रकृतिभावः अपि भवितुम् अर्हति किञ्च रूपत्रयं भवितुम् अर्हति होतृ ऋकारः इति प्रकृतिभावो नाम सन्धेः अभावः एवञ्च होतृ ऋकारः इत्यपि रूपं सिद्ध्यति सन्ध्यभावः भवितुम् अर्हति तत्तु वक्ष्यते अग्रिमप्रकरणमस्ति प्रकृतिभावप्रकरणं तत्र ऋत्यकः इति सूत्रं वर्तते अतः इह उभयत्रापि ऋत्यकः इति पाक्षिकः पक्षे उभयत्रापि प्रकृतिभावः भवति तत् अग्रिमे प्रकरणे वर्तते तत्रैव वयमपि जानीमः अस्तु एवञ्च सवर्णदीर्घसन्धेः विषये उक्तं सूत्रं तु एकमेव अकस्सवर्णे दीर्घः इति किन्तु तत्र वार्तिकद्वयम् आसीत् कश्चन विशिष्टः वर्णः अत्र आभ्यां सूत्राभ्याम् आदिष्टः इतः परं पूर्वरूपसन्धेः सूत्रं वर्तते एङः पदान्तात् अति पदान्तात् एङः अति अत् इति तपकरणम् एवञ्च ह्रस्वः अकारः इत्यर्थः अतः पदान्तात् एङः अतिपरे ह्रस्वे अकारे परे पूर्वः इति पदम् अनुवृत्तमस्ति अस्मिन् सूत्रे नास्ति अनुवृत्तमस्ति अतः पूर्वरूपं भवति इति अर्थः लभ्यते पदान्तात् एङः अतिपरे पूर्वरूपम् एकादेशः स्यात् उदाहरणार्थं हरे अव एवञ्च एङः अतिपरे अत्र हरे इति एकारः वर्तते तस्मात् ह्रस्वः अकारः वर्तते अतः एङः अतिपरे पूर्वरूपम् पूर्वम् एकारः अस्ति एकारः एव द्वयोः वर्णयोः स्थाने आदिश्यते हरेव किन्तु अत्र अकारः आसीत् इति ज्ञातुं लेखनकाले अवग्रहं लिखन्ति इदं चिह्नम् अवग्रहः इति कथ्यते अवग्रहः लेखनीयः इति व्याकरणसूत्रेण किमपि न उच्यते
एकादेशः अयम् एकारः अकारः अनयोः स्थाने एकारः एव आदिश्यते। किन्तु अकारः आसीत् इति ज्ञातुं येन च पठनकाले भ्रमः मास्तु इत्यतः अवग्रहचिह्नं लिख्यते। अतः अत्रापि हरेव अवग्रहचिह्नम् अस्ति, एवं विष्णो वा तत्रापि अवग्रहः वर्तते। अस्तु, इदं सूत्रम् अस्माभिः पूर्वमपि दृष्टमस्ति। अग्रिमं सूत्रं सर्वत्र विभाषा गोः। सर्वत्र इत्यस्ति, सर्वत्र इत्यनेन लोके वेदे च इत्यर्थः। अर्थात् इदं सूत्रं लोकेऽपि प्रवर्तते वेदेऽपि प्रवर्तते। किमर्थं सर्वत्र इत्युक्तम्? अन्यत्र कुत्रापि एवं न उच्यते खलु? सर्वत्रापि अन्येषु सूत्रेषु एकः पदान्तादति एकसवर्णदीर्घः एतानि सूत्राणि दृष्टानि, किन्तु कुत्रापि सर्वत्र इति पदं नासीत्। लोके वेदे च प्रवर्तते इत्येव अर्थः लभ्यते। अत्र किम् अस्मिन् सूत्रे सर्वत्र इति पदं किमर्थं प्रयुक्तम् इति प्रश्ने, एतस्मात् सूत्रात् पूर्वं यजुषि इति पदमस्ति, एवञ्च यजुषि तत्र यजुर्वेदः इति श्रुतमस्ति, एवञ्च यजुषि कानिचन सूत्राणि प्रवर्तन्ते इति उक्तं सर्वत्र विभाषा गोः इत्यस्मात् पूर्वं। तस्य यजुषि इत्यस्य सम्बन्धः अस्मिन् सूत्रे नास्ति इति दर्शयितुं सर्वत्र इति पदं प्रयुक्तम्। केवलं यजुषि न, सर्वत्र लोके वेदे उभयत्रापि इति वक्तुं सर्वत्र इति पदं प्रयुक्तम्। अतः पूर्वस्मिन् पूर्वं यजुषि इति पदम् आसीत्, तस्य निवृत्तिः तत् पदम् अत्र न सम्बध्यते इति दर्शयितुं सर्वत्र इति पदम् अस्मिन् सूत्रे योजितमस्ति। अतः एव वृत्तौ लिख्यते लोके वेदे च इति। लोके वेदे च एङन्तस्य गोः, गोः इति सूत्रे एव अस्ति पदम्, एङ् एङ् इति अनुवृत्तं तदन्तस्य इति अर्थः क्रियते। एवञ्च एङन्तस्य गोः अतिपरे वा प्रकृतिभावः स्यात् पदान्ते। एवञ्च अत्र उदाहरणं पश्यामः, गोः अग्रम्, गो अग्रम् अत्र समासः, एवञ्च इदानीं गो अग्रम् इति स्थिते एङन्तस्य गोः, अयं गोशब्दः एङन्तः ओकारान्तः वर्तते, पदस्य अन्ते अस्ति ओकारः। किमर्थम्? अत्र गोशब्दस्य पदत्वम् अस्ति एव। एवञ्च पदान्ते एङन्तः गोशब्दः अस्ति, तस्मात् अति ह्रस्वे अकारे परे प्रकृतिभावः भवति। प्रकृतिभावः इत्यनेन सन्ध्यभावः उच्यते, सन्धिः न भवति, प्रकृत्या यथा अस्ति तथा एव अवशिष्यते, सन्धिः न भवति। एवञ्च गो अग्रम् इत्येकं रूपम्। इत्येव सन्धिः नास्ति। पक्षे वा इति उक्तत्वात् पक्षे पूर्वरूपसन्धिः भवति पूर्वेण सूत्रेण, अतः पूर्वरूपसन्धिः भवति चेत् ओकारः एव द्वयोः वर्णयोः स्थाने आदिश्यते, तदा गोग्रम् इति रूपम्। गोग्रम् अस्तु, एवञ्च गो अग्रम् इत्यपि रूपं प्रकृतिभावे, गोग्रम् इति पूर्वरूपे रूपं सिद्ध्यति। अतः अत्र रूपद्वयं दत्तं, गो अग्रं गोग्रम्। ततः एङन्तस्य गोः इत्युक्तं, किमर्थम् एङन्तस्य इत्युच्यते इति चेत् चित्रगु अग्रं चित्रग्वग्रम्। अत्र चित्रगु इति पदमस्ति,
ततः अग्रम इति पदांतरम चित्रगु इति किञ्चित् समस्तं पदं तत्रापि गोशब्दः एव अस्ति किन्तु समासः वर्तते चित्राः गावः यस्य सः चित्राः गावः यस्य सः चित्रगुः तत्र समासे कृते गोशब्दस्य ह्रस्वः भवति अतः चित्र गु ओकारस्य उकार ह्रस्वः ओकारस्य ह्रस्वः नास्ति अतः ओकारस्य स्थाने उकारः भवति एवञ्च चित्रगुः इति प्रथमाविभक्तौ एकवचने रूपं सिद्ध्यति चित्राः गावः यस्य सः चित्रगुः चित्रगोः अग्रम् इति स्थिते इदानीं कथं भवति चित्रगु इत्येव प्रातिपदिकम् अतः चित्रगु अग्रम् अत्र गोशब्दः वर्तते अन्ते किन्तु अयं गोशब्दः एङन्तो न उकारान्तः अस्ति अतः अत्र प्रकृतिभावः न भवति ह्रस्वाकारः अपि वर्तते पदान्ते गोशब्दः अस्ति किन्तु एङन्तः नास्ति अतः अत्र प्रकृतिभावोऽपि न भवति एवञ्च एण्सन्धिः चित्रग्वग्रम् इति रूपम् एङन्तस्य किं चित्रग्वग्रम् एङन्तत्वं नास्ति अतः प्रकृतिभावः नास्ति ततः पदान्ते किं गोः पदान्ते इत्युक्तं यदि पदान्तत्वं नास्ति तर्हि अपि प्रकृतिभावः न भवति उदाहरणार्थं गोशब्दः तस्मात् अस इति प्रत्ययः पञ्चमी अथवा षष्ठी गो अस इति स्थिते अत्र गोशब्दः अस्ति एङन्तः गोशब्दः तस्मात् ह्रस्वः आकारः वर्तते किन्तु पदान्ते नास्ति अस्प्रत्यये कृते पदत्वं लभ्यते सुप्तिगन्तं पदं सुबन्तं पदं सम्पूर्णं पदम् इति वक्तुं शक्यते किन्तु गो इत्यस्य पदत्वं नास्ति तत्तु प्रातिपदिकम् अतः अत्र प्रकृतिभावः न भवति एवञ्च पूर्वरूपे गोः इति रूपम् अस्तु एवञ्च लोके वेदे च एङन्तस्य गोः अति ह्रस्वे अकारे अति वा विकल्पेन प्रकृतिभावः स्यात् पदान्ते गो अग्रं गोग्रं प्रकृतिभावपक्षे प्रकृतिभाव अभा प्रकृतिभावस्य अभावे पूर्वरूपम् एङन्तस्य किं चित्रगु अग्रं चित्रग्वग्रं पदान्ते किं गोः अस्तु अग्रिमं सूत्रम् अवङ् स्फोटायनस्य स्फोटायनः इति कश्चन वैयाकरणः तस्य मते अवङ् भवति इत्यर्थः अति इति निवृत्तम् एवञ्च अति इति पदम् अत्र न अस्मिन् सूत्रे न सम्बध्यते तेव अति इति निवृत्तं तर्हि किम् अचि अचिपरे इदं सूत्रं प्रवर्तते अचिपरे किं भवति पदान्ते गोः अवङ् वा स्यात् पदान्ते गोः अवङ् विधीयते अचिपरे समानम् उदाहरणं पुनः गो अग्रं एवञ्च अत्र अचिपरे अकारः अच् अचिपरे पदान्ते गोः पदान्ते वर्तते अतः गोः अवङ् अवङ् इति आदेशः नकारः इत् अव इत्यवशिष्यते नकारः इत् इत्यतः अयम् आदेशः अन्त्यस्य वर्णस्य स्थाने भवति अन्त्यः वर्णः ओकारः तस्य स्थाने अवादेशे गव इति रूपम्
इत्यनेन अन्त्यस्य स्थाने आदेशः गव अग्रम् ततः सवर्णदीर्घसन्धिः गवाग्रम् एवञ्च रूपत्रयं जातं सर्वत्र विभाषा गोः इत्यनेन प्रकृतिभावे कृते गो अग्रम् तस्याभावे पूर्वरूपं गोग्रम् शाकटायनस्य मते अवङ् भवति इत्यतः गवाग्रम् एवञ्च रूपत्रयं सिद्ध्यति अत्रापि पदान्ते इति वर्तते अतः प्रश्नः कृतः पदान्ते किं पदान्ते नास्ति चेत् किं गो इ सप्तमी एकवचन प्रत्ययः अत्र गो शब्दः अस्ति तस्मात् अच् वर्णः अच् इकारः वर्तते अतः किन्तु पदान्ते नास्ति सम्पूर्णमिदं पदम् इति सुप् प्रत्ययः अतः पदान्तत्वाभावात् अत्र अवङादेशः न भवति एवञ्च एचोयवायावः इत्यनेन अवादेशे कृते गव् इ गवि इति रूपम् यदि अवङ् भवति तर्हि गवे इति भवेत् यतः अव इति यकारान्तः आदेशः सः अतः गवे इति रूपं भवेत् एचोयवायावः क्रियते चेत् गव् अव् इति आदेशः भेदः वर्तते ततः व्यवस्थितविभाषया गवाक्षः इति पदं प्रयुक्तं गवाक्षः इति पदं प्रसिद्धमस्ति तत्र तत्रापि अवङ् भवति गवाम् अक्षि इव इति गवाम् अक्षि अक्षि नेत्रम् गवाम् इत्यनेन किरणानां सूर्यकिरणानाम् अक्षि इव अतः गवाक्ष इति पदं गवाम् अक्षि इव गवाक्षः अत्रापि गोशब्दः तस्मात् अक्षशब्दः समासः इति कारणात् पदत्वमस्त्येव गोशब्दस्य एवञ्च पदान्ते गोः अवङ् भवति गवाक्ष इति रूपं सिद्ध्यति गवाक्षः वातायनं गवां सूर्यकिरणानाम् अक्षि इव अतः गवाक्षः अत्र विकल्पः नास्ति अवङ्स्फोटायनस्य इत्युक्तं स्फोटायनस्य मते अवङ् भवति इति वर्तते किन्तु गवाक्षः इत्येकमेव रूपम् एवञ्च अवङादेशरहितं रूपं किमपि नास्ति तर्हि कथम् एकमेव रूपं सिद्ध्यति अत्र इति प्रश्ने तदर्थम् उक्तं व्यवस्थितविभाषया इति अत्र विभाषा वर्तते विभाषा विकल्पः इत्यर्थः विकल्पः व्यवस्थितः काचित् व्यवस्था अस्ति अत्र विकल्पे अर्थात् क्वचित् विभाषा इति यदा वदामः तत्र किम् अस्ति भवति न भवति इति अंशद्वयं वर्तते अर्थात् अवङ् भवति अवङ् न भवति इति अंशद्वयमस्ति चेत् तदा विभाषा इति व्यवहारः व्यवस्थितविभाषा नाम भवति न भवति इति अंशद्वयं सर्वत्र न सम्बध्यते केषुचित् उदाहरणेषु भवति न भवति अंशद्वयमपि सम्बध्यते उदाहरणं दृष्टम् अस्माभिः गवाग्रम् अवङ् भवति चेत् गवाग्रम् अवङ् न भवति चेत् गोग्रम् अथवा गो अग्रम् इति रूपं वर्तते एवञ्च भवति न भवति इति अंशद्वयमपि तत्र सम्बद्धमस्ति किन्तु सर्वत्र एवं भवेत् इति नास्ति गवाक्षः इत्यत्र भवति इत्यंशः एव सम्बध्यते न भवति इत्यंशः न सम्बध्यते एवं काचित् व्यवस्था परिकल्पिता चेत् तदा सा विभाषा व्यवस्थितविभाषा इति व्यवह्रियते एवञ्च सर्वत्र भवति न भवति सर्वेषु उदाहरणेषु भवति न भवति इत्यंशः न सम्बध्यते शिष्टप्रयोगम् अनुसृत्य
क्वचित् भवति इत्यंशः एव सम्बध्यते, क्वचित् न भवति इत्यंशः सम्बध्यते, क्वचित् अंशद्वयमपि सम्बध्यते। न भवति इत्यस्य अत्र उदाहरणं न दत्तं, केवलं भवति इत्यस्य उदाहरणं दत्तं गवाक्षः इति। भवति न भवति अंशद्वयस्य सम्बन्धः गवाग्रम् इति तत्र प्रदर्शितम् अस्ति। अस्तु, एवञ्च व्यवस्थितविभाषया गवाक्षः इति रूपम्। ततः अन्तिमं सूत्रम् इन्द्रे च गोश गोः अवङ् स्यात् इन्द्रे, इन्द्रशब्दे परे गोः अवङ् भवति। एवञ्च अत्रापि गो इन्द्र इति स्थिते अवङ्, एवञ्च गव इन्द्र गवेन्द्रः किमर्थमिदं सूत्रम् आरब्धम् इति चेत् वस्तुतः विकल्पनिवृत्त्यर्थम्। अवङ्स्फोटायनस्य इत्यत्र वा इति वर्तते, विकल्पेन अवङ् भवति। नित्यं तस्य विधानार्थम् इन्द्रे च इति सूत्रम् आरब्धम्, किन्तु यदि व्यवस्थितविभाषा इति स्वीक्रियते तर्हि इदं सूत्रं नापेक्षितं, सूत्रेण विनापि रूपं सिद्ध्यति। यथा गवाक्षः इत्यत्र अवङ् नित्यं भवति, एवमत्रापि नित्यम् इति वक्तुं शक्यते। अस्तु, इत्येवम् अत्र सन्धिप्रकरणम् अर्थात् अच्छन्धिप्रकरणं समाप्तम्। इतः परं प्रकृतिभावः इति प्रकरणं वर्तते। वस्तुतः इदं यत् सूत्रम् अस्माभिः दृष्टम् इदानीं सर्वत्र विभाषा गोः इति, इदं सूत्रं प्रकृतिभावप्रकरणे एव विद्यमानं। तत्र अष्टाध्याय्यां षष्ठाध्याये प्रथमपादे प्रकृत्यान्तःपादम् अव्यपरे इति सूत्रं वर्तते। प्रकृत्या इति पदमस्ति अत्र, ततः प्रकृतिभावप्रकरणम् आरभ्यते। तस्मिन् प्रकरणे एव सर्वत्र विभाषा गोः इति सूत्रमस्ति, किन्तु अत्रत्य उदाहरणानि पूर्वरूपेण सम्बद्धानि इति कारणात् इदं सूत्रम् अत्रैव उक्तं। पुनः अवङ्स्फोटायनस्य इति सूत्रं वर्तते, तेन सूत्रेण प्रकृतिभावः न विधीयते किन्तु अवङादेशः विधीयते। अतः तत्सम्बद्ध उदाहरणानि पूर्वरूपेण सम्बद्धानि, पुनः अन्यान्यपि सम्बद्धानि सूत्राणि वर्तन्ते, ततः इदमेकं सूत्रम् अस्मिन्नेव प्रकरणे दत्तम्। अन्यथा वस्तुतः इदं सूत्रं प्रकृतिभावप्रकरणसम्बद्धम्, अग्रिमप्रकरणेन सम्बद्धं भवति। अन्यानि अवशिष्टानि सूत्राणि अग्रिमे प्रकरणे उक्तानि सन्ति। अस्तु, प्रश्नः अस्ति वा तद्विषये? एवञ्च किं कर्तुं शक्नुवन्ति, एतावता तत्र अच्छन्धिप्रकरणे बहूनि सूत्राणि दृष्टानि, प्रसिद्धानि सूत्राणि कानिचन आसन् आरम्भे अस्माभिः अवलोकितं। सर्वाणि एतानि सूत्राणि अष्टाध्याय्यां षष्ठे अध्याये प्रथमे पादे वर्तन्ते। संहितायाम् इति कश्चन अधिकारः अस्ति, तस्मिन् अधिकारे इकोणचि एचोयवायवः सर्वाणि एतानि सूत्राणि वर्तन्ते। एवञ्च किमपि लिखित्वा भवन्तः गूगल् गणे योजयितुं शक्नुवन्ति, सम्पूर्णप्रकरणेन किम् उक्तं, किमपि चार्ट् रूपेण कृत्वा सर्वं विवरणं लेखनीयम् इति नास्ति, किन्तु कस्मात् कः वर्णः अस्ति चेत् किं भवति, तस्य अपवादः कः, कदाचित् अत्र विशेष अर्थविशेषे किमपि उक्तं भवति, अथवा ऋति ऋ वा इति कश्चन विशेषः उक्तः, एवं वार्तिकानि उक्तानि ओत्वोष्ठयो समासे वा इत्यादि वार्तिकानि आगतानि, इति विशेषाः अपि वर्तन्ते। अतः कस्मात् कः वर्णः अस्ति चेत् किं भवति, के के विशेषाः उक्ताः इति किमपि यदि उल्लिखन्ति तर्हि तत्र स्पष्टता आयाति। पुनः एकवारम् आरम्भतः सर्वाणि सूत्राणि दृष्ट्वा किमुक्तमस्ति अस्मिन् प्रकरणे इति प्रसिद्धसन्धयः एव वर्तन्ते, सवर्णदीर्घसन्धिः, पूर्वरूपसन्धिः, पररूपसन्धिः इत्येवं, किन्तु बहु तत्र अनेकविषयाः मध्ये मध्ये निविष्टाः, अतः यदि एकवारं सम्पूर्णं लिख्यते तदा तत्र स्पष्टता भवति।
मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते।